नमो नमः। सर्वेभ्यः महद्भ्यः नमांसि भूयांसि। संस्कृत अकादमी पक्षतः आयोज्यमान कार्यक्रमे अस्मिन् व्याख्यान माला विशेषे अहं न्यायशास्त्रे प्रमाणानुग्राहकस्तर्कः इत्यमुम् अंशम् अधिकृत्य किञ्चिदिव विज्ञापयामि। पदार्थतत्त्वज्ञानात् निःश्रेयसाधिगमः इति धिया प्रवर्तितं न्यायशास्त्रम्। वादे वादे जायते तत्त्वबोधः इति न्यायात् तत्त्वावबोधः वादलभ्यः प्रोक्तः। न्यायसूत्रकारः अक्षपादः वादं इत्थं लक्षयति। प्रमाणतर्कसाधनोपालम्भः सिद्धान्ताविरुद्धः पञ्चावयवोपपन्नः पक्षप्रतिपक्षपरिग्रहो वादः इति। प्रमाणेन तर्केण च स्वपक्षस्थापे वादजल्पवितण्डासु तिसृष्वपि प्रमाणतर्कसाधनोपालम्भत्वम् अन्वेति। वादार्थम् उपयुज्यमाने तर्के प्रमाणानुसरणं भवति। यद्यपि निश्चयसाधनं तु प्रमाणमेव न तर्कः, तथापि प्रमाणविषय विपर्ययशङ्का विघटितानि प्रमाणानि उपोद्बलयति तर्कः। अतएव अस्य तर्कस्य प्रमाणेन सह सन्निवेशः कृतः वादे सूत्रकृता। जल्पवितण्डयोः प्रमाणसाधन अभावात् तदर्थं क्रियमाणः परपक्षोपालम्भः निष्प्रयोजनः। अतः वादे उपयुज्यमानस्तर्कः सत्तर्कः इति, जल्पवितण्डयोः प्रयुज्यमानस्तर्कः असत्तर्कः इति च व्यवह्रियते। प्रमाणानि च प्रत्यक्षानुमानोपमानशब्दाः निर्दिष्टा एव। तर्कस्तु किं स्वरूपः, किं प्रयोजनः इति विचारयामः। तर्क्यन्ते प्रतिपाद्यन्ते तर्काः द्रव्यादिपदार्थाः इति योगार्थतया कृत्स्नापि आन्वीक्षकी तर्कशब्दाभिधेया। अथापि आगमाविरोधि न्यायस्तर्कः इति प्रमाणानुग्राहकयुक्तिः शास्त्रेऽस्मिन् तर्कशब्देन विवक्षिता। अतएव मन्वादिभिरपि आर्षं धर्मोपदेशं च वेदशास्त्र अविरोधिना यस्तर्केणानुसन्धत्ते स धर्मं वेद नेतरः इति स्मर्यते। सूत्रकारः अक्षपादोऽपि तर्कं न्यायांगतया अवदत्। अवयवनिरूपणानन्तरं तत्समुदायस्य अनुमानस्य प्राधान्येन अनुग्राहकत्वात् तर्कस्वनिरूपणं संगतम् इति मत्वा तर्कं प्रदर्शयति। तर्कस्य प्रामाणिकत्वं प्रमाणानुग्राहकत्वं च निरूपयति भाष्यकारः पक्षिलस्वामी इत्थम्। तर्को न प्रमाणसंगृहीतः न वा प्रमाणान्तरम्। प्रमाणानाम् अनुग्राहकः तत्त्वज्ञानाय कल्पते इत्यादिना। प्रमाणानि संशयिते विषये प्रवर्तितानि तर्केण अनुगृह्यन्ते। तत्त्वज्ञानविषयस्य विभागात् तत्त्वज्ञानाय कल्पते तर्कः इति। सोऽयम् इत्थम्भूतस्तर्कः
प्रमाणसहितः वादे साधनाय उपालम्भाय च अर्थस्य भवतीति एवमर्थं पृथगुच्यते प्रमेयान्तर्भूतोऽपि इत्यादिना। प्रमाणानुग्राहकस्य तर्कस्य कथम् अयथार्थत्वम् इति शंका जायेत। सत्यम् आरोपो द्विविधः, बुद्धिपूर्वकः अबुद्धिपूर्वकश्च। शुक्तिकादौ अबुद्धिपूर्वकः रजतारोपः, प्रतिमासु देवतारोपस्तु बुद्धिपूर्वकः। तर्कोऽपि तद्वत् बुद्धिपूर्वक आरोप एव। अतएव व्याप्यारोपेण व्यापकारोपस्तर्कः इति तल्लक्षणम् अभिहितम्। तथा च सति प्रतिवादिनः वचनानुसारेण असत्यमेव आहार्यमाणं साध्याभावं लिङ्गतया स्वीकृत्य तद्व्यापक अप्रामाणिकमेव निर्धूमत्वादि धर्मान्तरम् आरोप्यते। तत्र धूमादेः प्रत्यक्षसिद्धत्वेन आपाद्यमान निर्धूमत्वादेः अभावात् आरोपितविषयत्वं तर्कस्य इत्युच्यते। कथं पुनः संशयान्तर्भावे सति तर्कं पृथक् असूत्रयत् सूत्रकारः इत्युक्ते, निग्रहस्थानान्तर्भावेपि हेत्वाभासानां पृथग्वचनम् इव प्रयोजनभेदविवक्षया तर्कस्य पृथगुपन्यासः। प्रयोजनं तु तर्कस्य प्रतिपक्षविरोधिनः अनुग्रहं प्रमाणानां पूर्वाचार्यान् न्यरूपयन्। स खलु संभावनापरपर्यायो विपर्ययः प्रमाणं कारणम् इति कर्तव्यतांशनिवेशी सुखेन प्रवर्तयन् अनुगृह्णाति। प्रवादिनां प्रवृत्त्यर्थम् असत्यर्थमपि निश्चये संशयात् पृथगुद्दिष्टस्तर्कः इत्याह नो गुरुः इत्येवं रीत्या। एके मेनिरे न कथासु नैयायिकस्य प्रवृत्तिरुचिता विजयनिर्णयानुपपत्तेः। यस्यापि यस्य कस्यचित् कालेन परीक्षिता प्रज्ञा कदाचित् उपाध्यादिना निरुत्तरीकरणं दृश्यते। न वा सति निश्चये विचारकस्य प्रवृत्तिः उपपद्यते इति। तन्निरासाय सन्देहान्तर्भावेऽपि तर्कं पृथगुपदिश्य लक्षयित्वा वादादिषु प्रवृत्त्युपयोगिनं सूत्रयामास सूत्रकारः प्रमाणतर्कसाधनोपालम्भः इत्यादिना। प्रमाणानुग्राहकत्वं तर्कस्य इत्युक्ते कोऽर्थः? चक्षुषो दीप इव प्रमायां साध्यायां सहकारी भवति इति। प्रमाणानुग्राहकत्वं तु विषयपरिशोधनद्वारेण विदधत् तत्त्वज्ञानाय कल्पते इत्याह जयन्तभट्टः न्यायमञ्जर्याम्। भाष्यकारः पक्षिलस्वामीपि वदति, प्रमाणपदेन अत्र न्यायो ग्राह्यः, तत्त्वव्यवस्था च न्यायाश्रया। प्रतिज्ञादयः पञ्च अवयवाः समूहम् अपेक्ष्य अवयवा इत्युच्यन्ते। तेषु प्रमाणसमवायः। तत्र आगमः प्रतिज्ञा, हेतुरनुमानम्, उदाहरणं प्रत्यक्षम्, उपनय उपमानम्। सर्वेषाम् एकार्थसमवाये सामर्थ्यप्रदर्शनं निगमनम् इति सोऽयं परमो न्यायः इत्येव। पञ्चावयववाक्यरूपे अस्मिन् सतर्काणां प्रमाणानां समवायः। परमार्थतस्तु तर्कपूर्वकनिश्चयः विनिश्चयः। प्रत्यक्षादीनां तर्कसहायानां निर्णयफलत्वमस्ति इति कथयन्ति वाचस्पतिमिश्राः तात्पर्यटीकायाम्। प्रमाणतत्त्वावधारणाय प्रयुक्तं करणतया
इति कर्तव्यताम् अपेक्षते। तर्कश्च प्रमाणविषययुक्तायुक्तविचारात्मा प्रमाणं युक्ते अर्थे प्रवर्तमानम् अनुजानन् अनुगृह्णाति। तदनुगृहीतं प्रमाणं तत्त्वनिर्णयाय समर्थं भवति। तर्कस्य प्रामाणिकत्वं न्यायाङ्गत्वं च आचक्षते उदयनाचार्याः न्यायकुसुमाञ्जलौ। न चैतत् अनागमम्। न्यायाङ्गतया तर्कं व्युत्पादयतः सूत्रकारस्य अभिमतत्वात्, अन्यथा तद्व्युत्पादनवैयर्थ्यात् इति। तर्कसत्त्वे एव अनुमानं निर्दुष्टम् इति नास्माभिः कल्प्यते। महर्षिणैव पदार्थमध्ये तर्क उद्दिष्टः लक्षितश्च। प्रमाणसहकारित्वम् आचक्षाणैः उदयनाचार्यैरपि न्यायकुसुमाञ्जलौ चतुर्थस्तबके व्याघातावधिराशङ्का तर्कशङ्कावधिर्मतः इति तर्को निरूपितः। व्याप्तिग्राहकतया तदुपयोगित्वाभावे तद्व्युत्पादनमेव व्यर्थं स्यात्। यो हेतुः अनुकूलतर्कविशिष्टो भवति सः प्रयोजकः। तर्क अविशिष्टः हेतुः अप्रयोजकः असद्धेतुः। स च पक्षे साध्यं साधयितुम् अक्षमः। तदेव विचिन्त्य उदयनाचार्या ब्रुवते यत्र अनुकूलतर्को नास्ति सोऽप्रयोजकः इति। व्याप्तिग्राहक कार्यकारणभावस्य अनुकूलतर्कत्वेन व्यवहारः क्रियते। महर्षि गौतमोऽपि तर्कम् इत्थं लक्षयति। अविज्ञाततत्त्वे अर्थे कारणोपपत्तितः तत्त्वज्ञानार्थम् ऊहस्तर्कः इति। सामान्यतो ज्ञाते विशेषतश्च अज्ञाते धर्मिणि एकपक्षानुकूलकारणदर्शनात् तस्मिन् संभावना प्रत्ययः भवितव्यतावभासः तदितरपक्षशैथिल्यापादनेन तद्ग्राहकं प्रमाणम् अनुगृह्णत् सुखं प्रवर्तयन् तत्त्वज्ञानार्थी भवति। यः ऊहः स तर्कः इति सूत्रार्थं याचष्टे जयन्तभट्टः। तदेव विवृतम् आनन्तरिकैः नैयायिकैः व्याप्यारोपेण व्यापकारोपस्तर्कः इति। आहार्यारोपविशेषः तर्कयामि इति अनुभवात् जिज्ञासा विशेषनिवर्तकः मानसव्याप्यो जातिविशेषस्तर्कः। स च तर्कः किं प्रयोजकः इत्युक्ते तत्त्वज्ञानार्थः। तत्त्वम् अबाधितप्रकारः। तस्य ज्ञानं तत्त्वज्ञानं तस्मै कल्पते, उत्साहते, उत्पद्यते, न तु साक्षात् साधयति अप्रमाणत्वात्। कथं पुनरयं तर्कः तत्त्वज्ञानार्थः न तत्त्वज्ञानमेव इत्याशङ्क्य अनवधारणात् इति समाधत्ते भाष्यकारः। अनुजानामि इति अयम् एकतरं धर्मं कारणोपपत्त्या न तु अवधारयति, न निश्चिनोति एवम् इदम् इत्थम् इति। तत्त्वज्ञानविषय अभ्यनुज्ञालक्षणात् ऊहात् भावितात् प्रसन्नात् अनन्तरं प्रमाणसामर्थ्यात् तत्त्वज्ञानम् उत्पद्यते इति तर्कः तत्त्वज्ञानार्थः। अतः तर्कः निश्चयात् अत्यन्तविलक्षणः अनिश्चयरूपः। तेन अयथार्थः परिगणितः। वरदराजः एकादशशतकीयः नैयायिकः स्वीयग्रन्थे तार्किकरक्षायां तर्कं विवृणोति। तर्कः व्यभिचारशङ्कानिवृत्तिद्वारा उपयोगी प्रमाणानुग्राहकश्च इति वदति। प्रमाणानुग्राहकत्वं नाम पक्षे विपक्षजिज्ञासा विच्छेदः तदनुग्रहः इति लक्षयति। तत्र तर्कं विवृणोति। अनिष्टप्रसञ्जनं तर्कः
इति प्रसज्यते अनेन इति प्रसंगः। समुचितयोः अनिष्टयोः प्रसञ्जनं तर्कः। अनिष्टप्रसंगो नाम एकार्थ एकधर्म अभ्युपगमे द्वितीयस्य नियतप्राप्तिरूपः। वादिप्रतिवादिनोः उभयोरपि प्रमाणरूपत्वेन तदितरस्वीकाररूपत्वेन सम्प्रतिपन्नस्यापि अनिष्टप्रसञ्जनं तर्कः इत्यर्थः। तत्र अनिष्टं द्विविधं भवति, प्रामाणिकपरित्यागः अप्रामाणिकपरिग्रहश्च। एतद्विविधस्यापि अनिष्टस्य प्रसञ्जनं तर्को भवति। सिद्धव्याप्तिकधर्मयोः व्याप्याङ्गीकारेण अनिष्टप्रसञ्जनम् इति विवृणोति केशवमिश्रः। अनिष्टस्य साध्याभावव्यापकहेत्वादेः प्रसञ्जनम् इति विवृणोति अन्नंभट्टः। तत्र प्रथमस्योदाहरणम् इदमुदकं पिपासाशामकम् उदकत्वात् सम्मतवत् इत्यनुमाने हेतोः अप्रयोजकतायां प्रामाणिकपरित्यागरूपोऽयं तर्कः। द्वितीयस्योदाहरणम् इदमुदकम् अन्तर्दाहकं न भवति विशिष्टोदकत्वात् सम्मतवत् इत्यनुमाने साध्यानङ्गीकारशङ्कायाम् अयम् अप्रामाणिकस्वीकाररूपस्तर्कः। यः पीतोदकः तेन परेण सह पीतोदकत्वाकारेणैव तुल्यमित्यर्थः। व्यभिचार ज्ञान विरह सहकृत सहचार ज्ञानं व्याप्तिग्राहकम् इत्यवोचत् गङ्गेशोपाध्यायः। तत्तद्वह्न्यादिसत्त्वे तत्तद्धूमादि सत्वं तत्तद्वह्न्याद्यभावे तत्तद्धूमाद्यभावः इत्याकारक अन्वयव्यतिरेकाभ्यां सहचारज्ञानं व्याप्तिं ग्राहयति। सहचारज्ञानमिव व्यभिचाराभावोऽपि व्याप्तिग्राहकः हेतुः। तदभाववद्वृत्तित्वरूपव्यभिचारो हि व्याप्तिं प्रतिबध्नाति। एवं प्रतिबन्धकाभावविधया कारणकोटौ व्यभिचाराभावस्य प्रवेशः। व्यभिचार इव व्यभिचारशङ्कापि व्याप्तिग्रहप्रतिबन्धकः। तन्निवारणम् अनिष्टप्रसञ्जनरूपेण तर्केण क्रियते इति व्याप्तिग्रहे तर्कस्यावसरः। भूयोदर्शनं व्याप्तिग्राहकम् इत्याहुः मीमांसकाः। कार्यमात्रं प्रति प्रतिबन्धकाभावस्य कारणत्वनियमात् यत्र सकृद्दर्शनेन व्यभिचारशङ्का नापैति तत्र भूयोदर्शनस्य उपयोगः। यदि भूयोदर्शनादपि दोषमाहात्म्यात् हेतुरस्तु साध्यं मास्तु इत्याकारक व्यभिचारशङ्का नापैति तत्र तर्कस्य अपेक्षा भवति। पर्वते धूमोऽस्तु वह्निर्मास्तु इति शङ्का धूमो यदि वह्निव्यभिचारी स्यात् तर्हि वह्निजन्यो न स्यात् इत्याकारक अनिष्टप्रसञ्जनात्मकेन तर्कज्ञानेन निवार्यते। वह्न्यभाववत्यपि धूमः स्यात् इति शङ्का जायेत। सा वह्निधूमयोः कार्यकारणभाव अनुसन्धानात् वारयितुं शक्यते। कारणं विना कार्यस्यानुपपत्तेः। यद्ययं वह्निमान् न स्यात् तदा धूमवान् न स्यात् इति कार्यकारणभावः शङ्काम् अपनयति। क्वचित् कारणं विना यदि कार्यं भविष्यति तदा अहेतुक एव स्यात् इति तत्रापि आशंका जायते। सा तु व्याघातवशात् अपसारणीया। यदि हि कारणं विना कार्यं भवति तदा धूमार्थं वह्नेः तृप्त्यर्थं भोजनस्य च नियमतः कारणत्वं न स्यात् इत्यादिना व्याघातेन। यत्र स्वत एव शङ्का न जायते तत्र तर्कस्य अपेक्षैव नास्ति। तर्कस्यापि व्याप्तिज्ञानमेव कारणं। तेन व्याप्तिज्ञानेनैव
व्यभिचारशङ्का निवृत्तिर्भवति चेत् तर्कः किमर्थः इति प्रश्नस्य त्रिविधमस्ति समाधानं। व्याप्तिज्ञानेन अनाहार्यशङ्काया एव निरासः सम्भवति। आहार्यज्ञाने तु व्याप्तिज्ञानं न प्रतिबन्धकम्। आहार्यज्ञानं नाम बाधकालीन इच्छाजन्यं ज्ञानम्। अतः आहार्यशङ्का निवृत्तिः तर्केण क्रियते। अनिष्टप्रसञ्जनात्मकेन तर्केण आपादकज्ञाने द्वेषो जन्यते। तेन च आपादकज्ञाने इच्छाप्रतिबन्धः क्रियते। एवञ्च इच्छारूपकारणाभावादेव आहार्यशङ्का नोत्पद्यते इति तर्के व्यभिचारशङ्कानिवर्तकत्वम् अस्ति इति एकं समाधानम्। उत्तेजकत्वेन कारणत्वम् इति द्वितीयं समाधानम्। व्यभिचारशङ्का प्रतिबन्धकत्वे तर्कस्य उत्तेजकत्वम् अस्ति इति उत्तेजकाभावविशिष्ट व्यभिचारशङ्का विरह सम्पादकत्वम् अस्ति। तदापादकापत्तित्वेन आहार्य अनाहार्य साधारण तद्विशिष्टबुद्धित्वावच्छिन्नं प्रति प्रतिबन्धकतया तर्कस्य व्यभिचारशङ्कानिवर्तकत्वम् इति चरमं समाधानम्। अनिष्टप्रसङ्गः इत्यनेन इष्टापादन विपर्यय अपर्यवसानयोः उभयोरपि निरासः। यत्किञ्चिदिदम् अनिष्टप्रसञ्जनमात्रस्यापि तर्कलक्षणाभावात् व्याप्तिम् अवलम्ब्य इति लक्षणशेषः अध्याहर्तव्यः। तेन मूलशैथिल्य तन्निबन्धनानां विरुद्धादीनां च तर्काभासानां निरासो भवति। व्याप्तिग्रहण भूमौ अनिष्टप्रसङ्गस्य अनौपयोगिकतया पक्षधर्मिण्येव तत्प्राप्त्यर्थं पक्ष इत्यपि तर्कलक्षणे अध्याहर्तव्यम्। तेन तदभावरूपायाः आश्रयासिद्धेः व्युदासो भवति। नन्वेवं तर्हि यत्र व्याप्तिपक्षधर्मयोः अङ्गत्वं तत्र रूपसाकल्येन अवश्यं भवितव्यम् इति नियमः। तथा सति तर्केऽपि रूपसाकल्यापत्तिः न चैवमस्त्विति वाच्यम्। साधनलक्षणस्य अतिव्यापकत्वादिति चेत् सत्यम् उभयोरपि व्याप्तिपक्षधर्मताङ्गत्वम् अस्ति एव। केवलं तर्के पक्षधर्मत्वम् आरोपितमेव अङ्गम् इति विशेषः। एवञ्च पक्षे व्याप्यारोपेण अनिष्टव्यापकारोपस्तर्कः इति लक्षणं पक्षधर्मिणि अपि अभ्युपगतव्याप्यं प्रति व्यापकारोपस्तर्कः इति ज्ञातव्यम्। तात्पर्यपरिशुद्धावपि एवमुच्यते। आरोपितपक्षधर्मत्वेन प्रसिद्धव्यापिना लिङ्गेन अनिष्टप्रसङ्गात्मा प्रमाणानुज्ञापनफलं संशयविपर्यय विषये पर्यवसानेन इह आत्मप्रत्ययः ऊहा विषयक प्रत्ययस्तर्कः इति। तत्रापि आरोपितपक्षधर्मत्वेन प्रसिद्धव्यापिना लिङ्गेन अनिष्टप्रसङ्गात्मा इत्येतावल्लक्षणं। शेषं तु तत्प्रकार आविष्करण फलमात्रम् इति द्रष्टव्यम्। तर्कस्य साधनवदेव व्याप्तिपक्षधर्मताङ्गत्वेपि न तत्प्रतिपादकापेक्षा वादिप्रतिवादिनोः तत्र तदानीम् अविवादात् साधने तु तत्प्रतिपादनम् अपेक्षितम् विवादात् इति विशेषः। तत्र तर्को द्विविधः। विषयपरिशोधकः व्याप्तिग्राहकश्च इति। आद्यो यथा निर्बन्धिः स्यात् तर्हि निर्धूमोऽपि स्यात् इति। अर्थात् पर्वते यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात् इति। अनेन तर्केण पर्वते वह्निरूपविषयस्य परिशुद्धिः क्रियते।
यतो अत्र वन्यभावो व्याप्यः धूमाभावो व्यापकः। जलह्रदे वन्यभावो वर्तते, अत एव तत्र धूमाभावोऽपि। न चैवं पर्वते, यदि तत्र जलह्रद इव वन्यभावो भवेत् तदा धूमाभावः स्यात्, न त्वेवम्। तस्मात् धूमदर्शनेन अग्निरस्ति इति वादी तर्केण जयो भवति। द्वितीयो यथा धूमो यदि वह्निव्यभिचारी स्यात् तर्हि वह्निजन्यो न स्यात् इति। एवं व्यभिचारशङ्का निवृत्तिद्वारेण अनुमानप्रमाण अनुग्राहको भवति तर्कः। यदि प्रथमशङ्का निवृत्तौ पुनः कश्चित् शङ्कते यत् कारणं विना कार्यं कुतो न मन्यते इति, तदा सा शङ्का व्याघातरूपेण तर्केण वारणीया भवति। प्रथमा तु कार्यकारणभावभङ्गप्रसङ्गात्मकेन तर्केण वारिता भवति, द्वितीया तु व्याघातात्मकेन तर्केण बाध्या इति भावः। स च तर्कः अङ्गपञ्चकसम्पन्नः तत्त्वज्ञानाय कल्पते। अंगपंचकं तु व्याप्तिः, तर्काप्रतिहतिः, अवसानं विपर्यये, अनिष्ट अननुकूलत्वम् इति तर्काङ्गपञ्चकम् इति वदति वरदराजः तार्किकरक्षायाम्। प्राचीननैयायिकैस्तु तर्कः एकादशविधः प्रोक्तः। व्याघातः, आत्माश्रयः, इतरेतराश्रयः, चक्रकाश्रयः, अनवस्था, प्रतिबन्धिकल्पना, लाघवकल्पना, गौरवम्, उत्सर्गः, अपवादः, वैजात्यम् इति। नव्यास्तु व्याघातादीनाम् अप्रसञ्जनरूपत्वात् न तर्कात्मकत्वम्, किन्तु पञ्चविधत्वमेव तर्कस्य इत्याहुः। प्रथमोपस्थितत्वम्, उत्सर्गः, लाघवम्, विनिगमनाविरहः, गौरवम् इत्यादिकं तु प्रसंग अनात्मकत्वात् न तर्कः, किन्तु प्रमाण सहकारित्व रूप साधर्म्यात् तथा तर्कत्वेन व्यवहारः इति विश्वनाथः विशदयति न्यायसूत्रवृत्तौ। स्वस्य स्वापेक्षितत्वे अनिष्टप्रसंगः आत्माश्रयः, तदपेक्ष्यापेक्षितत्वनिबन्धनः अनिष्टप्रसंगः अन्योन्याश्रयः, तदपेक्ष्यापेक्ष्यापेक्षित्वनिबन्धनः अनिष्टप्रसंगः चक्रकम्, अनवस्थित परंपर उपाधिनाम् अनिष्टप्रसंगः अनवस्था, तदन्य अबाधितार्थस्तु व्याप्तिग्राहक एव। यस्य कस्यचित् वस्तुनः उत्पत्तौ अव्यवधानेन स्वापेक्षणम् आत्माश्रयः, एकस्य उत्पादे इतरापेक्षा, इतरस्य तु तदपेक्षा इति इतरेतराश्रयः। एकस्य उत्पादे व्यक्त्यन्तरापेक्षा, तदुत्पादे च तृतीयव्यक्त्यपेक्षा, तस्याश्च प्रथमव्यक्त्यपेक्षा इत्यादि क्रमेण त्रिचतुरादि नियम संख्या व्यक्तीनां परस्पर सापेक्षत्वोत्पत्तिमत्वं चक्रकाश्रयः। एवं रीत्या अन्योन्याश्रयादीनां लक्षणानि युक्तानि। ननु आत्माश्रयादि तर्काणां व्याघात पर्यवसायित्वाभावे तर्कत्वमेव न स्यात्। तत्पर्यवसाने तु व्याहतिरूपः अनिष्टप्रसंगः एक एव अस्तु किमन्यैः इति चेत् सत्यम्। यथा व्याप्त्यभावनिबन्धनानाम् अनैकान्तिक विरुद्धादीनां व्याप्यत्वासिद्ध पर्यवसानत्वेपि तदनादृत्य द्वारभेदात् पृथग आभासत्वं निरूपितं, तद्वत् आत्माश्रयादीनां व्याघातपर्यवसायित्वसाधारण्येऽपि तदनादरेण पृथगेव तर्कभेदत्वम् उक्तम् इति बोद्धव्यम्। अननुकूलत्वम् इत्यपि तर्कस्य अंगं भवति।
विरुद्धहेत्वाभासवत् व्यतिरेकदृष्टान्तः। यथा विरुद्धो नाम हेत्वाभासः प्रतिपक्षं साधयति, तथा तर्कस्य प्रतिपक्षसाधकत्वेन प्रतिवादिनः अनुकूलत्वरहितत्वम् अननुकूलत्वम् इत्यर्थः। अंगान्तरवैकल्यनिबन्धनानां तर्काभासानाम् उदाहरणानि उदयनाचार्य कृत बौद्धधिक्खाराख्ये आत्मतत्त्वविवेकग्रन्थे प्रदर्शितानि। मिथः परस्पर विरोध मूल शैथिल्य इत्यादिना बौद्धाधिकार ग्रंथेन बाह्यार्थ निराकरण परतया बौद्धेन तावत् अष्टौ तर्काः उपन्यस्ताः। यस्य हि क्वचिन् निषेधत्व अपरपर्यायम् असत्वं तदेव अव्यापकं नाम। तस्य पुनः स्वलक्षणस्य विरुद्धत्वात् अविधेयत्वं प्रसज्यते। इत्येवम् अष्टभिः तर्कैः बौद्धेन दृश्य निराकरणे क्रियमाणे तद्दूषयति सिद्धान्ती मिथः विरोधो मूल शैथिल्य इष्टापादन अननुकूलत्व विपर्यय अपर्यवसान रूप तर्काभासत्वात् इत्यादिना महता ग्रंथ संदर्भेण। तत्र मिथः विरोधः तावत् अष्टानामपि तर्काणां साधारणो धर्मः दोषः। यदव्यापकं तत् सर्वत्रापि अविधेयम् इति प्रतिबन्धकस्यापि असिद्धत्वम् इत्येवम् एतादृश आभासकत्व प्रपञ्चः आत्मतत्त्वविवेकग्रन्थे विवृतः। तत्र अनित्यशब्दः इति वादिना प्रतिज्ञाते तत्र जातिवादिना प्रसञ्जितानां किमिदं नित्यम् अनित्यं वा भिन्नम् अभिन्नं वा कार्यम् अकार्यं वा इत्यादीनां नित्यसमजात्युत्थान प्रकाराणाम् अतिप्रसंगभेद विषयाणाम् आभासत्वं न्यायपरिशिष्टाख्ये ग्रन्थे उदयनाचार्यैः प्रपञ्चितम्। एवं रीत्या तर्कः यद्यपि अयथार्थ विषयः अयथार्थे परिगणितः तथापि प्रमाणानाम् उपकारकः सहायकः भवति तत्त्वनिर्णय विषये इति कृत्वा प्रमाणानुग्राहकस्तर्कः इत्येवं निरूपितं नैयायिकैः इति शम्। శ్రీగురుభ్యో నమః। చాలా చాలా సంతోషం అండి. చాలా చక్కగా సమయానికి